नमस्कारः। ईपीजी पाठशालायां भवतां स्वागतम्। अहमस्मि डॉक्टर हरीशचंद्र तिवारी, नवदेहलीस्थ राष्ट्रीय संस्कृत संस्थान मानित विश्वविद्यालय जयपुर परिसरस्य साहित्य विभागे सहायकाचार्यः। चतुर्थे पाठे भवद्भिः दुर्दिन नामधेयस्य पञ्चमाङ्कस्य प्रवहण विपर्यय नामधेयस्य षष्ठाङ्कस्य च अध्ययनं पूर्वपाठे भवद्भिः कृतम्। इदानीम् अवसरः अस्ति सप्तम अष्टमाङ्कयोः अध्ययनस्य। अत एव अस्य पाठस्य नाम अस्ति मृच्छकटिकस्य सप्तमाष्टमाङ्कयोः प्रमुखानाम् अंशानां सप्रसङ्गं व्याख्या। अत्र सप्तमाङ्कः यः वर्तते तस्य नाम अस्ति आर्यकापहरणम्। अत्र भवद्भिः पूर्वपाठे पठितमपि आर्यकः वर्धमानकस्य प्रवहणे तिष्ठति। मृच्छकटिकस्य नायिका वसन्तसेना च स्थावरकस्य प्रवहणे तिष्ठति। अस्य परिणामः भवति आर्यकस्तु प्राप्नोति चारुदत्तस्य सामीप्यं, वसन्तसेना प्राप्नोति सकारस्य सामीप्यम्। एकस्य सुपरिणामः भवति, अपरस्य च दुष्परिणामः भवति, यस्य वर्णनम् अनयोः अग्रिमयोः अङ्कयोः द्रष्टुम् उपलभ्यते। आर्यकः राजा भवति, चारुदत्तस्य शरणं प्राप्य वसन्तसेनायाः कण्ठमोटनं भवति। तत्र सकारस्य पार्श्वे यदा वसन्तसेना गच्छति स्थावरकस्य प्रवहणमाध्यमेन, तदा सकारः किं कथयति, चेटं बिटं च, भो मारय एनां वसन्तसेनां, बारं बारं प्रणयाचनं मया क्रियते, परन्तु अनया प्रणयाचनं मम न स्वीक्रियते, अतएव एनां मारय, अत्र विजने देशे कोऽपि न पश्यति इति सकारः मारयितुं वसन्तसेनां प्रेरयति चेट् बिटौ। परन्तु अस्य मृच्छकटिकस्य चेटः भवतु बिटः वा भवतु, अत्र तु चौरः अपि धर्मशास्त्रीयविचारैः सम्बलितः दृश्यते। अत्र चेटः कथयति नाहम् एतादृशं पापकर्म करिष्यामि, यतोहि एतादृशं पापकर्म अहं करिष्यामि तर्हि अनेकाः देवताः माम् अवलोकयिष्यन्ति। सकारः कथयति अत्र कोऽपि न द्रक्ष्यति, कः द्रक्ष्यति भवन्तम्, अतएव मारयेनां पापकर्म कुरु। परन्तु सः कथयति भूदेवता पश्यति, चन्द्रः पश्यति, सूर्यः पश्यति, वनदेवताः पश्यन्ति, अतएव एतादृशं पापकर्म अस्माभिः न आचरणीयम् इति कृत्वा चेटः विदूषकश्च एतादृशं पापकर्म कर्तुं तत्परौ न भवतः। तदा सकारः स्वयमेव वसन्तसेनां चेट विटौ पृथक् कृत्वा एकान्ते वसन्तसेनां नीत्वा वसन्तसेनां कथयति म्रियस्व गर्भदासी, म्रियस्व, नाट्येन कंठे निपीडयन् वसन्तसेनां मारयति। तदा वसन्तसेना मूर्छिता भवति। मूर्छितां मृतशरीरां वसन्तसेनां पत्रैः आच्छादयति सकारः। तदनु सः जानाति यत् वसन्तसेना मृता इति। एवं कृत्वा सः अधिकरणिकं गच्छति, तत्र न्यायालये व्यवहारं लेखयति कि केनचित् वसन्तसेना मारिता इति व्यवहार नाम्नि अग्रिमे अंके कथावस्तु आगमिष्यति। अनेन प्रकारेण अस्य अंकस्य नाम, अष्टमाङ्कस्य नाम वसन्तसेना मोटनमिति। यतोहि अस्मिन्नेव अंके वसन्तसेनायाः कंठे निपीडयन् सकारः तां मारयति, अतः वसन्तसेना मोटनम् इति अस्य अंकस्य नाम वर्तते। अस्तु, आर्यकापहरणस्य वसन्तसेना मोटनस्य च अनयोः सप्तमष्टमाङ्कयोः अत्र अध्ययनं
भवन्तः कर्तुं गच्छन्ति। आर्यकापहरण नामके सप्तमाङ्के गोपालपुत्रस्य आर्यकस्य अपहरण संबंधिनी घटना वर्णिता अस्ति। अत्र चारुदत्तः विदूषकश्च वसन्तसेनायाः आगमनं प्रतीक्षेते। तस्मिन्नेव समये प्रवहणम् आगच्छति। विदूषकः वसन्तसेनाम् अवतारणाय प्रवहणम् उद्घाटयति, परन्तु सः झटिति चारुदत्तं कथयति, भोः न वसन्तसेना, वसन्तसेनः खलु एषः इति। तदा चारुदत्तः स्वयं पश्यति, ततः तत्र आर्यकं ज्ञात्वा तस्मै अभयदानं करोति। चारुदत्तः तस्य निकटं चेटमाध्यमेन कर्तयित्वा तत् कूपे पातयति। ततः आर्यकं स्वप्रवहणेन गृहं गन्तुं कथयति। तौ अपि गृहं प्रति गच्छतः अनेन प्रकारेण सप्तमाङ्कः समाप्तिमेति। अत्रत्यः श्लोकाः किं यात्यस्य पुरः शनैः प्रवहणं तस्यान्तरं मार्गते भग्नेक्षे परिवर्तनं प्रकुरुते छिन्नोऽथवा प्रग्रहः वर्तमान्तोज्झितदारुवारितगतिर्मार्गान्तरं याचते स्वैरं प्रेरितगोयुगः किमथवा स्वच्छन्दमागच्छति। अस्य पद्यस्य अन्वयः इत्थमस्ति। किम् अस्य पुरः प्रवहणं शनैः याति तस्य अन्तरं मार्गते अक्षये भग्ने परिवर्तनं कुरुते अथवा प्रग्रहः छिन्नः वर्तमान्तोज्झितदारुवारितगतिः मार्गान्तरं याचते अथवा स्वैरं प्रेरितगोयुगः स्वच्छन्दम् आगच्छति। किं शब्दार्थाः इत्थं सन्ति। किम् इति जिज्ञासायाम् अस्य वर्धमानकस्य पुरः अग्रे प्रवहणम् अन्यत् शकटं शनैः मन्दं मन्दं याति गच्छति। तस्य पुरो गच्छतः प्रवहणस्य अन्तरं गन्तुम् अवकाशं मार्गते अन्विष्यति। अक्षे शकटे भग्ने त्रुटिते सति परिवर्तनं तस्य निःसारणं तथा अन्यस्य नियोजनम् इत्यर्थः। कुरुते विदधाति अथवा इति शब्दः विकल्पार्थकः। प्रग्रहः वृषभबन्धनरश्मिः, छिन्नः भग्नः अथवा उत वर्तमान्तोज्झितदारुवारितगतिः वर्तमानः मार्गस्य अन्ते मध्यभागे उज्झितं परित्यक्तं यद्दारुकाष्ठं तेन रुद्धा वारिता गतिः गमनं यस्य सः तादृशः सन् मार्गान्तरम् अन्यं पन्थानं याचते प्रार्थ्यते अथवा स्वैरं मन्दं प्रेरितं गोद्वयं येन तादृशः सन् स्वच्छन्दं यथेच्छम् आगच्छति आयाति। किं प्रसङ्गः अस्ति अस्य पद्यस्य। प्रस्तुतमिदं पद्यं महाकविशूद्रकविरचितमृच्छकटिकस्य सप्तमाङ्कात् प्रगृहीतं विद्यते। अत्र चारुदत्तः वसन्तसेनायाः आगमने विलम्बातिशयात् नैकाः शङ्काः कुर्वन् कथयति यत् व्याख्या किम् अस्य वर्धमानकस्य अग्रे किमपि अन्यत् प्रवहणं शनैः शनैः गच्छति तथा च स्वप्रवहणम् अग्रे कर्तुम् अवकाशं रिक्तस्थानं वा अन्विष्यति अथवा प्रवहणस्य चक्रे भग्ने सति तस्य चक्रस्य निःसारणं तथा अपरस्य चक्रस्य नियोजनं सः कुरुते अथवा वृषभबन्धनरज्जुः भग्ना किम् अथवा सर्वकारस्य आज्ञया राजकर्मचारिभिः तस्य गमनमार्गः काष्ठादिना रुद्धः येन सह अन्यं पन्थानं प्रार्थयते किम् अथवा शनैः शनैः सानन्दं गोयुगं प्रेरयन् आगच्छति किम्। एवं प्रकारेण चारुदत्तः वसन्तसेनां प्रवहणेन नीत्वा वर्धमानकः न आगतः इति विषये नैकाः शङ्काः करोति। अस्मिन् पद्ये सन्देहालङ्कारः शार्दूल विक्रीडितं च छन्दः। अन्यः श्लोकः नरपतिपुरुषाणां दर्शनात् भीतः सन्निगडचरणत्वात् सावशेषापसारः अविदितमधिरूढो यामि साधोस्तु याने परभृत इव नीडे रक्षितो वायसीभिः इति पद्यम् अस्ति। अस्य पद्यस्य अन्वयः नरपतिपुरुषाणां दर्शनात् भीतः
सनिगटचरणत्वात् सावशेषापसारः वायसीभिः नीडे रक्षितः परभृत इव साधो यानि अविदितम् अधिरूढः यामि। शब्दार्थ नरपति पुरुषाणां नरपतेः राज्ञः पुरुषाणां अधिकारिणां रक्षिणाम् इत्यर्थः। कोकिल पक्षे नरपति पुरुषाणां शाकुनिकानाम् इति भावः। दर्शनात् अवलोकनात् भीतः अतिभीतः सनिगडचरणत्वात् निगडेन शृङ्खलया सहितः सनिगडः सशृङ्खलः चरणः पादः यस्य तस्य भावः तत्त्वं तस्मात् चरणस्य सशृङ्खलत्वात् इति हेतोः। कोकिलपक्षे शनिगडः इव बाल्यान् मन्दगमनः चरणः पादः यस्य तस्य भावः तत्त्वं तस्मात् सावशेषापसारः सावशेषः किञ्चित् अवशिष्टः अपसारः पलायनं यस्य तादृशः अहं वायसीभिः काकीभिः नीडे कुलाय रक्षितः पालितः परभृतः कोकिलः इव साधो सज्जनस्य आर्यचारुदत्तस्य याने प्रवहणे अविदितम् अज्ञातं यथा स्यात् तथा अधिरूढः अधिष्ठितः सन् यामि व्रजामि। प्रसङ्गः अस्ति। प्रस्तुतोऽयं श्लोकः शूद्रकविरचितमृच्छकटिकस्य सप्तमाङ्कात् परगृहीतो वर्तते। अत्र गुप्तरूपेण प्रवहणे स्थितः आर्यकः चिन्तयति यत् राज्ञः अधिकारिणां दर्शनात् अतिभीतः चरणयोः निगडेन बद्धत्वात् पूर्णरूपेण पलायनं कर्तुम् असमर्थः अहम् आर्यकः काकीभिः स्वनीडे पालितः कोकिल इव सज्जनस्य आरुचारुदत्तस्य प्रवहणे अज्ञाततया अधिरूढः सन् गच्छामि। अत्र उपमालङ्कारः मालिनी छन्दस्य नन मययुतेयं मालिनी भोगिलोकैः इति लक्षणमस्ति। कोकिला पक्षिणी विद्यते। सा किं करोति? स्वकीयम् अंडं वायस्याः नीडे स्थापयति। वायसी भ्रमवशात् तत् स्वकीयम् अंडं मत्वा रक्षति पालयति च इति प्रसिद्धिः। एनां प्रसिद्धिम् आदाय एव कविना श्लोके एवं वर्णनं कृतमस्ति। अन्यः श्लोकः विधिनैवोपनीतस्त्वं चक्षुर्विषयमागतः अपि प्राणानहं जह्यां न तु त्वां शरणागतम्। अन्वयः विधिना एव उपनीतः त्वं चक्षुर्विषयम् आगतः अहं प्राणान् अपि जह्यां तु शरणागतं त्वां न। अस्य पद्यस्य शब्दार्थः इत्थं सन्ति। विधिना एव भाग्येन एव उपनीतः अत्र प्रापितः त्वम् आर्यकः मम चारुदत्तस्य चक्षुर्विषयं नेत्रगोचरम् आगतः प्राप्तः असि। अहं प्राणान् अपि जह्याम् अहं चारुदत्तः स्वकीयान् प्राणान् अपि त्यजेयं तु परन्तु शरणागतं शरणार्थम् आगतं त्वाम् आर्यकं न जहामि। प्रसङ्गः अस्य पद्यस्य अस्ति। प्रस्तुतोऽयं श्लोकः महाकविशूद्रकप्रणीतस्य मृच्छकटिकस्य सप्तमाङ्कात् प्रगृहीतोऽस्ति। अत्र यदा स्वयमेव प्रवहणम् अधिरुह्य चारुदत्तः पश्यति तदा प्राप्नोति तत्र वसन्तसेना नास्ति अपि तु कश्चन अन्यः एव पादलग्नं निगडं वहन् महात्मा अस्ति। तदा चारुदत्तः तं पृच्छति को भवान् इति। सः प्रवहणस्थः जनः कथयति शरणागतो गोपाल प्रकृतिरार्यकोऽस्मि इति। तदा चारुदत्तः तं पृच्छति किं घोषाद् आनीय योऽसौ राजा पालकेन बद्धः इति। तदा आर्यकः वदति अथ किं? तदा चारुदत्तः शरणागतस्य आर्यकस्य रक्षणं मम परमः धर्मः इति धियां निधाय कथयति भाग्यवशात् अत्र प्रापितः त्वम् आर्यकः मया इदानीं दृष्टोऽसि। अतः अहं स्वप्राणान् अपि त्यक्तुं शक्नोमि परन्तु शरणागतस्य तव रक्षणं कदापि त्यक्तुं नैव शक्नोमि। स्वकीय प्राण परित्यागेनापि तव जीवनरक्षां करिष्याम्येव। एतद्विषये त्वया किञ्चिदपि चिन्ता न कार्या इति भावः। अत्र पथ्यवक्त्रा छन्दः अस्य च लक्षणं युजोश्चतुर्थतो जेनो पथ्यावक्त्रं प्रकीर्तितम् इति। इदानीं मृच्छकटिके अष्टमाङ्कस्य प्रमुखानाम् अंशानां व्याख्यां भवन्तः पठन्ति। ततः पूर्वं किञ्चित् कथावस्तु अत्र स्मार्यते। वसन्तसेना मोटन नामकोऽयम् अष्टमाङ्कः अस्ति यत्र सकारः वसन्तसेनां मारयितुं प्रयतते इति वर्णितमस्ति।
प्रथमे दृश्ये आर्द्रचीवरहस्तः बौद्धभिक्षुकः पुष्पकरण्डक जीर्णोद्यानं प्रविशति। सकारः तं ताडयितुं प्रयतते परन्तु बिटः सकारात् तं रक्षति। द्वितीये दृश्ये प्रवहणाधिरूढा वसन्तसेना चेतः स्थावरकश्च प्रविशति। सकारः प्रवहणे वसन्तसेनां दृष्ट्वा विचलितो भवति। सः बिटं कथयति यद् प्रवहणाधिरूढा राक्षसी चौरो वा प्रतिवसति इति। तदा बिटः प्रवहणे वसन्तसेनां पश्यति। वसन्तसेना आत्मरक्षणार्थं बिटं प्रार्थयते। बिटः सकारं पद्भ्यामेव चलितुं कथयति परन्तु सकार एतत् न स्वीकरोति। सः वसन्तसेनाम् अनुकूलयितुं यतते तस्याः चरणयोश्च पतति। वसन्तसेना तां स्वपादेन ताडयति। सकारः क्रुद्धः सन् बिटं चेटं च वसन्तसेनां मारयितुम् आदिशति किन्तु तौ एतत् क्रूरं कर्म कर्तुं न स्वीकुरुतः। सकारः तौ पृथक् पृथक् कृत्वा स्वयमेव वसन्तसेनां कंठे निपीडयन् मारयति। वसन्तसेना मूर्छिता भवति। तृतीये दृश्ये चेटेन सह बिटः पुनः प्रविशति। बिटेन वसन्तसेनायाः विषये पृष्टः सकारः तं तस्याः मूर्छितं शरीरं दर्शयति। बिटः दुःखाक्रान्तः सन् विलपति। सकारः चेतं गृहीत्वा स्वगृहे निगडबद्धं कृत्वा वसन्तसेनायाः शरीरं शुष्कपत्रैः आच्छाद्य च स्वयमेव न्यायालये व्यवहारं लेखयति यत् अर्थस्य कारणात् सार्थवाह चारुदत्तेन मदीयं पुष्पकरण्डकं जीर्णोद्यानं प्रवेश्य वसन्तसेना व्यापादिता इति। चतुर्थदृश्ये बौद्धभिक्षुः प्रविशति। सः स्वकीयम् आर्द्रचीवरं शोषयितुं स्थानम् अन्विष्यति। अस्मिन्नेव समये वातालीपुञ्जिते शुष्कपत्रसञ्चे कस्यचित् निःश्वासशब्दैः श्रूयते। वसन्तसेना संज्ञां लब्ध्वा हस्तं दर्शयति। भिक्षुः पत्राणि अपसार्य पश्यति। वसन्तसेनां प्रत्यपि जानाति च। वसन्तसेना पानीयम् आकाङ्क्षति। भिक्षुः तदुपरि आर्द्रचीवरं गालयति। ततः वसन्तसेना संज्ञां लब्ध्वा उत्तिष्ठति। भिक्षुः पटान्तेन तां विजयति। अतः परं भिक्षुः वसन्तसेनां बौद्धविहारं प्रति गमयति। एवं प्रकारेण अष्टमाङ्कस्य कथावस्तु सम्पन्नतामेति। अत्र विचारणीयाः व्याख्याः श्लोकाः इत्थं सन्ति। पञ्चजनाः येन मारिताः स्त्रियं मारयित्वा ग्रामो रक्षितः अबलश्च चाण्डालो मारितः अवश्यं स नरः स्वर्गं गाहते। अस्य पद्यस्य अन्वयः अस्ति येन पञ्चजनाः मारिताः स्त्रियं मारयित्वा ग्रामः रक्षितः अबलः चाण्डालः च मारितः सः नरः स्वर्गम् अवश्यं गाहते। शब्दार्थाः सन्ति येन जनेन पञ्चजनाः पञ्चवाक्पाणिपादापायुपस्थरूपाः कर्मेन्द्रियजनाः मारिताः स्वस्वविषयेभ्यो निवार्य स्वाधीनीकृताः स्त्रियम् अविद्यारूपां स्त्रियं मारयित्वा तत्त्वज्ञानेन विनाश्य ग्रामः आत्मा शरीरं वा रक्षितः परिपालितः च तथा अबलः दुर्बलः चाण्डालः चाण्डालसदृशो अहङ्कारः मारितः विनाशितः सः पूर्वोक्तवैशिष्ट्ययुतः नरः मनुष्यः स्वर्गं सुरलोकम् अवगाहते प्राप्नोति। प्रसङ्गस्य पद्यस्य अस्ति। प्रस्तुतमिदं पद्यं मृच्छकटिकस्य अष्टमाङ्कात् प्रगृहीतं विद्यते। अत्र भिक्षुः संसारस्य सर्वेषां पदार्थानाम् अनित्यत्वं प्रकटयन् स्वर्गगमनाय कीदृशः मनुष्यः अर्हः भवति इति वर्णयति। भिक्षुः कथयति येन जनेन पञ्चानां कर्मेन्द्रियाणां स्वस्वविषयेभ्यो निवारणं कृतमस्ति येन च अविद्यां विनाश्य शरीरं रक्षितमस्ति येन च दुर्बलः अहङ्कारः विनाशितः अस्ति। एतादृशः पूर्वोक्तवैशिष्ट्यत्रयविशिष्टः जनः एव स्वर्गलोकं प्राप्नोति नान्यः इति। अत्र पञ्चजनाः स्त्रियं ग्रामः चाण्डालः चेति शब्दाः लक्षणया क्रमेण पञ्चज्ञानेन्द्रियाणि अविद्यां शरीरम् आत्मा वा अहङ्कारः च इत्यर्थान् बोधयन्ति।
अत्र वैतालीय छन्दः अस्य च लक्षणं षड्विषमेष्टौ समे कलास्ताश्च समे शुर्नो निरन्तराः न समात्र पराश्रिता कला वैतालीयन्ते रलौ गुरु। भिक्षुः स्वर्गगमनाय चित्तशुद्धिं कारणत्वेन वर्णयति। अग्रे कथयति च शिरो मुण्डितं तुण्डं मुण्डितं चित्तं न मुण्डितं किं मुण्डितं यस्य पुनश्च चित्तं मुण्डितं साधु सुष्ठु शिरस्तस्य मुण्डितं। श्लोकः अमीहि वृक्षाः फलपुष्पशोभिताः कठोरनिष्पन्दलतोपवेष्टिताः नृपाज्ञया रक्षिजनेन पालिताः नरा सदारा इव यान्ति निर्वृतिम्। अस्य पद्यस्य अन्वयः फलपुष्पशोभिताः कठोरनिष्पन्दलतोपवेष्टिताः अमी वृक्षाः नृपाज्ञया रक्षिजनेन पालिताः सदारा नरा इव निर्वृत्तिं यान्ति। फलपुष्पशोभिताः फलै पुष्पैश्च अलङ्कृताः कठोरनिष्पन्दलतोपवेष्टिताः परिपुष्टाभिः लताभिः समन्तात् आलिङ्गिताः अमी वृक्षाः एते तरवः नृपाज्ञया राज्ञः आदेशेन रक्षिजनेन रक्षकलोकेन पालिताः रक्षिताः स्वदाराः सपत्नीकाः नरा इव पुरुषा इव निर्वृत्तिं सुखं यान्ति लभन्ते। अस्य पद्यस्य प्रसङ्गः अस्ति। प्रस्तुतोऽयं श्लोकः महाकवि शूद्रकविरचित मृच्छकटिकस्य अष्टमाङ्कात् प्रगृहीतोऽस्ति। अत्र प्रकृतेः मानवीकरणं कुर्वाणेन विटेन उद्यानस्य शोभा वर्णिता अस्ति। सः कथयति फलैः पुष्पैश्च शोभायमानाभिः लताभिः समन्तात् आलिङ्गिताः अमी वृक्षाः राजाज्ञया रक्षकैः संरक्षिताः सपत्नीकाः पुरुषा इव नितरां सुखं लभन्ते। अर्थात् येन प्रकारेण सपत्नीकाः पुरुषाः आनन्दिताः भवन्ति तथैव लताभिः आलिङ्गिताः वृक्षाः अपि आनन्दिताः शोभायमाना वा भवन्ति। प्रस्तुत पद्ये उपमालङ्कारः समासोक्त्यलङ्कारः वंशस्थं छन्दश्च विद्यते। अपरः श्लोकः छायासु प्रतिमुक्तशष्पकवलं निद्रायते गोकुलं तृष्णार्तैश्च निपीयते वनमृगैः रोष्णं पयः सारसं सन्तापादति संकितैर्न नगरी मार्गो नरैः सेव्यते तप्तां भूमिमपास्य च प्रवहणं मन्ये क्वचित् संस्थितम्। अस्य पद्यस्य अन्वयः अस्ति गोकुलं छायासु प्रतिमुक्तशष्पकवलं निद्रायते तृष्णार्तैः वनमृगैः च उष्णं सारसं पयः निपीयते संतापात् अतिशङ्कितैः नरैः नगरी मार्गः न सेव्यते मन्ये तप्तां भूमिम् अपास्य प्रवहणं क्वचित् संस्थितमस्ति। शब्दार्थः गोकुलं गवां कुलं छायासु अनातपेषु प्रतिमुक्तशष्पकवलं प्रतिमुक्ताः परित्यक्ताः नवतृणग्रासाः येन यत्र वा तद्यथा स्यात् तथा निद्रायते विश्राम्यतीति तृष्णार्तैः पिपासितैः वनमृगैः वन्यपशुभिः च तथा उष्णं सूर्यकिरणप्रभावात् तप्तं सारसं सरोवरस्थं पयः जलं निपीयते आस्वाद्यते संतापात् औष्ण्यात् अतिशङ्कितैः अतिशङ्काग्रस्तैः नरैः लोकैः नगरीमार्गः उज्जयिन्याः मार्गः नैव सेव्यते आश्रीयते मन्ये तर्कयामि तप्ताम् उष्णां भूमिं धराम् अपास्य परित्यज्य प्रवहणं शकटयानं क्वचित् कुत्रचित् शीतलस्थाने संस्थितम् अवस्थितम्। प्रसङ्गः अस्ति प्रस्तुतोऽयं श्लोकः महाकवि शूद्रक विरचित मृच्छकटिकस्य अष्टमाङ्कात् प्रगृहीतोऽस्ति। अत्र विटः ग्रीष्मसन्तापं वर्णयति चिन्तयति च यत् सन्तापातिशयात् प्रवहणस्य आगमने विलम्बः भवति इति। व्याख्या सकारोक्तं मध्याह्नसन्तापं समर्थयन् विटोऽपि प्रवहणानागमने विलम्बहेतुं प्रतिपादयन् कथयति गवां समुदायः शष्पकवलं परित्यज्य
छायासु निद्राम् अनुभवति। तृष्णया आर्ताः वन्यपशवः सरोवरस्य औष्णं जलं पिबन्ति। सूर्यकिरणसन्तापस्य भयात् मनुष्याः नगरस्य राजमार्गे न चलन्ति। अतः अहं तर्कयामि यत् सन्तप्तां भूमिं परित्यज्य तत्प्रवहणं क्वचित् शीतलप्रदेशे संस्थितं भवेत्। प्रकृतपद्ये स्वभावोक्तिः अलङ्कारः साधुर्विक्रीडितं च छन्दः। अन्यः श्लोकः पश्यन्ति मां दश दिशो वनदेवताश्च चन्द्रश्च दीप्तिकिरणश्च दिवाकरोऽयं धर्मानिलौ च गगनश्च तथान्तरात्मा भूमिस्तथा सुकृति दुष्कृति साक्षीभूताः। अस्य पद्यस्य अन्वयः अस्ति सुकृत दुष्कृत साक्षीभूताः दश दिशाः वनदेवताः च चन्द्रः च दीप्तकिरणः अयं दिवाकरः च धर्मानिलौ च गगनं च तथा अंतरात्मा च तथा भूमिः मां पश्यति। अस्य पद्यस्य शब्दार्थः सुकृत दुष्कृत साक्षीभूताः पुण्यस्य पापस्य च साक्षात् द्रष्टारः। दश संख्याकाः दिशः आशाः वनदेवताः अरण्याधिदेवताः च तथा चन्द्रः शशी च तथा दीप्तकिरणः प्रखरकिरणः अयं पुरोदृश्यमानः दिवाकरः दिनकरः धर्मः सुकृतम् अनिलः पवनः गगनः आकाशं तथा अंतरात्मा जीवात्मा तथा भूमि पृथ्वी मां पापकारणं बिटं पश्यन्ति अवलोकयन्ति। प्रसंगः अस्ति अस्य पद्यस्य। प्रस्तुतोऽयं श्लोकः महाकविसूद्रकविरचितमृच्छकटिकस्य अष्टमाङ्कात् प्रगृहीतोऽस्ति। अत्र राजस्यालः सकारः बिटं प्रति वसन्तसेनायाः वधार्थम् आदिशति। कथयति च पापं कुर्वाणं कोऽपि त्वाम् अस्मिन् विजने प्रदेशे न द्रक्ष्यति इति। अस्य प्रत्युत्तरं ददत् बिटः कथयति यत् पुण्यस्य पापस्य च साक्षीभूताः पूर्वादयः दश दिशाः वनदेवताः चन्द्रः प्रखरकिरणः अयं सूर्यः धर्मः वायुः आकाशः अंतरात्मा पृथ्वी च पापकारणं मां पश्यन्ति। एतेषां साक्षित्वे अहं पापं कर्तुं न शक्नोमि। प्रस्तुत श्लोके अप्रस्तुत दिशादीनां पश्यन्ति इति क्रियया सह सम्बन्धः अस्ति। अतः तुल्योगितालङ्कारः। साक्षीभूताः इति पुल्लिङ्गे बहुवचनस्य रूपमस्ति। अत्र आवश्यकतानुसारं लिङ्गवचनयोः विपरिणामः भवति। अत्र वसन्ततिलका छन्दः। अन्यः श्लोकः दाक्षिण्योदकवाहिनी विगलिता याता स्वदेशं रतिः हाहालङ्कृतभूषणेषु वदने क्रीडारसोद्भासिनी हा सौजन्यनदीप्रहासपुलिने हा मादृशामाश्रये हा नश्यति मनमथस्य विपणिः सौभाग्यपण्याकरः। अस्य पद्यस्य अन्वयः अस्ति दाक्षिण्योदकवाहिनी विगलिता रतिः स्वदेशं याता हाहालङ्कृतभूषणे सुवदने क्रीडारसोद्भासिनी हा प्रहासपुलिने सौजन्य नदी हा मादृशामाश्रये हा मनमथस्य विपणिः सौभाग्यपण्याकरः नश्यति। शब्दार्थः दाक्षिण्योदकवाहिनी औदार्य रूप जलस्य नदी विगलिता समाप्ता रतिः कामदेवस्य पत्नी स्वदेशं स्वर्गलोकं याता गता अलङ्कृतभूषणे अलङ्कृतं भूषणं यस्याः सा तद् संबोधने रूपं सुवदने हे सुमुखी क्रीडारसोद्भासिनी कामक्रीडारसस्य प्रकाशिके हा प्रहासपुलिने प्रकृष्टं हास्यमेव सैकतं यस्याः सा तत्संबोधने रूपं हा प्रहासपुलिने इति सौजन्य नदी सुजनतारूप सरित हा इति खेदे मादृशामाश्रये मत्सदृशानां विटानां धनदानादिना पोषिके हा मनमथस्य विपणिः हा हता इदानीं कामस्य पणिवीथिका सौभाग्यपण्याकर हाव भाव विलासादि सौंदर्य रूप विक्रय द्रव्यस्य निधि नश्यति नाशं गच्छति। प्रस्तुतोऽयं श्लोकः महाकविसूत्रकविरचितमृच्छकटिकस्य अष्टमाङ्कात् प्रकृतोऽस्ति। अत्र शकारस्य मुखात् वसन्तसेनावधम् आकर्ण्य मर्माहतो बिटः तस्याः गुणान् वर्णयन् विलपति। बिटः षड्भिः सम्बोधनपदैः मृतां वसन्तसेनां सम्बोधयन् विलपन् च
कथयति औदार्यरूप जलमयी नदी समाप्ता कामदेवस्य पत्नी रतिः स्वदेशं स्वर्गं गता हा हा अलंकृत भूषणे शुभदने क्रीडारसोदभासिनी हा प्रहासपुलिने सौजन्य नदी हा मादृशाम आश्रये हा हा मनमथस्य विपणिः हाव भाव विलासादि सौंदर्य रूप विक्रय द्रव्यस्य निधि नाशम गच्छति इति। अत्र रूपकालंकारः शार्दूल विक्रीडितं छन्दश्चास्ति। प्रस्तुत श्लोके कानिचन प्रथमान्तानि कानिचन संबोधनानि च पदानि हा इति खेदसूचकम् अव्ययपदं संबोधनान्तपदैः सहयोज्यते। प्रकृतपद्ये करुणरसस्य छटा काव्यस्य किमपि सौन्दर्यं प्रकटयति। मृच्छकटिकस्य सप्तमष्टमाङ्कयोः प्रयुक्तानां प्रमुखपारिभाषिकशब्दानां व्याख्या इदानीं क्रियते। स्थावरकः सकारस्य सेवकः संवाहकः चारुदत्तस्य भूतपूर्वसेवकः द्योतकरः अन्ते बौद्धभिक्षुः। वर्धमानकः चारुदत्तस्य सेवकः अस्ति। विटः सहकारस्य सहचरः। विटः वसन्तसेनायाः सहचरः अपि अस्ति। चेटः वसन्तसेनायाः सेवकः। भग्नः शब्दस्य अर्थः छिन्नः। नीडं नीडं पदस्य अर्थः कुलायः। कुलायो नीडम् अस्त्रियाम् इत्यमरः। स्वर्गं सुरलोकं स्वर्व्ययं स्वर्गनाकस्त्रिदिवस्त्रिदशालया इत्यमरः। शष्पं शष्पं बालतृणं घासो यवसम् इत्यमरः। छाया छाया सूर्यप्रिया कान्तिः प्रतिबिम्बम् अनातपः इत्यमरः। दिशः दिशस्तु ककुभः काष्ठा आशाश्च हरितश्च ताः। विपणिः शब्दस्य अर्थः विपणिः पथ्यवीथिका इत्यमरः। क्रय विक्रयस्थलम् इति उच्यते। विषय इदानीं विषयसङ्ग्रहः भवद्भिः मृच्छकटिकस्य सप्तमाङ्कस्य अष्टमाङ्कस्य च प्रमुखानाम् अंशानाम् अध्ययनं भवद्भिः कृतं। भवद्भिः अत्र पठितम्। अत्र भिक्षुः कथयति शिरो मुण्डितं तुण्डं मुण्डितं चित्तं न मुण्डितं किम मुण्डितं यस्य पुनश्च चित्तं मुण्डितं साधु सुष्ठु शिरस्तस्य मुण्डितं। स्वर्गगमनाय कीदृशः जनः योग्यः भवति अत्र भिक्षुणा अतीव सुन्दरेषु शब्देषु प्रतिपादितमस्ति। तस्य कथनस्य आशयः अस्ति शिरोमुण्डनेन तुण्डमुण्डनेन चित्तमुण्डनेन च जनः स्वर्गगमनाय पात्रं नैव भवति। अतीव स्वर्गमनस्य कृते तु सर्वप्रथमं चित्तस्य मुण्डनम् आवश्यकम्। अतः यस्य चित्तशुद्धिः भवितुम् अर्हति, यस्य चित्तशुद्धिः अस्ति स एव स्वर्गाय योग्यः भवति इति। अत्र अनेन प्रकारेण बिटः अपि यदा वसन्तसेनां मारयितुं सकारः बिटं चेटं च आदिशति, अत्र बिटः अपि ज्ञायते धर्मशास्त्रीयान् विचारान् धारयति। सः निषेधति। सः कथयति नाहम् एतादृशं पापकर्म कर्तुम् इच्छामि। तत्र एकं पद्यं पठति। पश्यन्ति मां दश दिशो वनदेवताश्च चन्द्रश्च दीप्तिकिरणश्च दिवाकरोऽयं धर्मानिलौ च गगनश्च तथान्तरात्मा भूमिस्तथा सुकृति दुष्कृति साक्षीभूता। सकारः कथयति अस्मिन् विजने देशे त्वां कोऽपि न द्रक्ष्यति, अतः मारय वसन्तसेनां। परन्तु एतादृशः ज्ञानी अस्ति। बिटः कथयति मां दश दिशः पश्यन्ति, भूमिदेवता मां पश्यति, दिवाकरः पश्यति, चन्द्रः पश्यति, धर्मानिलौ च पश्यतः गगनश्च पश्यति तथा अन्तरात्मा च पश्यति। अतएव एतादृशं क्रूरं कर्म अहं कथमपि कर्तुं न शक्नोमि। एतादृश धर्मशास्त्रीयं विचारं धारयति बिटः। परन्तु तत्र सकारः अपि एतादृश पापकर्मणि दक्षः वर्तते। स अन्ते वसन्तसेनायाः कण्ठं निपीड्य तां मारयति। एवं प्रकारेण अत्र बहूनि पद्यानि समागतानि सन्ति। अत्र तु केचन मुख्याः एव अंशाः अस्माभिः नैकानि पद्यानि अत्र सन्ति येषाम् अध्ययनं ग्रन्थमाध्यमेन करणीयं भवति। परन्तु एवम् अवश्यमेव वक्तुं शक्यते कि एतानि सर्वाण्यपि पद्यानि अस्य कवेः वैशिष्ट्यम् अभिव्यञ्जन्ति, काव्यप्रणयेन चातुरीम् अभिव्यञ्जन्ति, व्यवहारोपयोगिनीं शिक्षां च ददति इत्यत्र नास्ति कश्चन सन्देहः। धन्यवादः। नमस्कारः।